अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। गतदिवसे वयम् आरम्भं कर्तुं प्रयत्नं कृतवन्तः, परन्तु केनापि कारणेन तद् ह्यः तु न जातं। तर्हि ततः वयम् इदानीम् अग्रे गच्छामः। वाक्यपदीयविषये एकं पूर्वं विवरणं तु मया दत्तं। तस्यैव पुनः एकवारं पुनस्मरणं कुर्मः वयं। तत्र महाभाष्ये प्रसंगवशात् तत्र उपनिबद्धस्य व्याकरण आगमस्य कियता कालान्तरेण महाभाष्यस्य अध्येतृसम्प्रदाय विच्छेदेन अभ्याससम्प्रदायस्य विच्छेदः जातः। तेन उत्सन्नकल्पस्य व्याकरणागमस्य तथा पूर्वमुक्तं चन्द्राचार्येण किं कृतमिति व्याकरणमूलभूतं रावणरचितं कुत्र उपलतले लिखितम् इति। उपलतले लिखितं व्याकरणागमम् अवाप्य कः कृतवान् एतत् सर्वं? वसुरातो नाम आचार्यः। वसुरातो नाम आचार्यः व्याकरणागमम् अवाप्य पुनर्जीवितस्य पुनः तस्य प्रचारम् अभिलक्ष्यन् भगवता भर्तृहरिणा किं कृतमिति वाक्यपदीयं नाम व्याकरण आगम सर्वस्वभूतं निबन्धं रचयामास इति तस्य वस्तुतः आमुखरूपेण वस्तुनिर्देशात्मक। भवन्तः जानन्ति यदा मङ्गलाचरणं द्वित्रिप्रकारकं कर्तुं शक्यते। आशीर्वादार्थकमपि कर्तुं शक्यते, नमस्कारार्थकं कर्तुं शक्यते, वस्तुनिर्देशरूपं कर्तुं शक्यते इति भिन्नभिन्नप्रकारेण मङ्गलाचरणं कर्तुं शक्नुवन्ति। कारणं तत्र एवं नास्ति, एक एव प्रकारः इति नास्ति। भिन्नभिन्नप्रकारेण यः ग्रन्थकर्ता भवति, यः आरम्भकर्ता भवति, तस्य चिन्तनानुसारं, तस्य विचारानुसारं तत्र तथा कर्तुं शक्नोति। तर्हि अत्र वस्तुनिर्देशात्मकं किं करोति? अत्र वस्तुनिर्देशात्मकं मङ्गलाचरणम् आचार्यः करोति। तर्हि एतस्य आरम्भे किञ्चित् वदामि अहम्। एवमस्ति, एकैक तत्र कारिकायाः एवमस्ति, तत्र एक कारिकातः अपरकारिकापर्यन्तं कश्चन विषयः भवति। तदाधारेण खण्डशः एतस्य विवरणं चलति। तत्पूर्वं ब्रह्मकाण्डविषये तत्र किं प्रतिपाद्यमस्ति इति अहं तु मम प्रथमवर्गे तु प्रतिपादितवान्। तर्हि अत्र वयं पश्यामः चेत् प्रथमकारिकातः आरभ्य चतुर्थकारिकापर्यन्तं ब्रह्मस्वरूपं प्रतिपादयति। शब्दब्रह्मणः स्वरूपप्रतिपादनपरमस्ति। किं? प्रथमकारिकातः चतुर्थकारिकापर्यन्तं भवति एतत्। तर्हि तत्र वयम् एतावत् मनसि निधाय इदानीं वयम् आरम्भं कुर्मः। तत्र पश्यामि, अहम् एकवारं कारिकां पठामि। कारिकां पठित्वा तदनन्तरं वयं तस्य एकैकस्याः कारिकायाः विवरणं पश्यामः। तत्र अहं पश्यामि, अहम् एकवारं भवन्तः किञ्चित् अहं न जानामि, प्रथमवारमेव अहम् एतादृश टेक्स्ट् तत्र आन्लैन् द्वारा पाठयामि। यदि अहं वदामि चेत्, श्लोकं पठामि चेत्, भवन्तः किञ्चित् कालपर्यन्तं भवतः मैक् अन्म्यूट् कृत्वा यदा अहं पठामि तद् भवन्तः अपि उच्चारणं कुर्वन्तु, तदनन्तरं मैक् आफ् कुर्वन्तु इति मम। एवं वयं प्रयत्नं कृत्वा पश्यामः एकवारं।
यदा यदा यस्य गृहे महान् कोलाहलः अस्ति ते न कुर्वन्तु, अन्ये कुर्वन्तु। अहं पठामि, भवन्तः अपि पठन्तु। श्लोकं वयम् आरम्भे द्विवारं कारिकां पठामः, तदनन्तरं पुनः यदा कारिकायाः विवरणं समाप्य एकवारं पुनः उच्चारणं कृत्वा पुनः अग्रिमकारिकां प्रति गच्छामः। एषः सम्प्रदायः भवेत्। तर्हि प्रथमं कारिकां वयं पश्यामः इदानीम्। अहं वदामि, भवन्तः अपि वदन्तु। अनादिनिधनं ब्रह्म अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरम् शब्दतत्त्वं यदक्षरम् विवर्तते अर्थभावेन विवर्ते विवर्तते अर्थभावेन अर्थभावेन प्रक्रिया जगतो यतः प्रक्रिया जगतो यतः एकवारं पुनः पठामः। अनादिनिधनं ब्रह्म अनादिनिधनं ब्रह्म शब्दतत्त्वं शब्दतत्त्वं यदक्षरम् यदक्षरम् विवर्तते अर्थभावेन विवर्तते अर्थभावेन प्रक्रिया जगतो यतः प्रक्रिया जगतो यतः एवं तत्र एवमस्ति। अनादिनिधनं ब्रह्म शब्दतत्त्वं यत् अक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतः यतः इति अस्ति। तत्र विवर्तते इति क्रियापदम् अस्ति। विवर्तते इति क्रियापदम् अस्ति। विवर्तते इति अस्ति। विवर्तते इत्युक्ते कः अर्थः भवति? विवर्तते इत्युक्ते भासते इत्यर्थः। विवर्तते इत्युक्ते भासते इत्यर्थः। भासते इत्यस्य किं विवरणम् इति अहम् अनन्तरं वदामि। इदानीं वयं प्रथमम् एकवारम् एतस्य अन्वयक्रमं पश्यामः। विवर्तते, भासते इति तत्र तस्य अर्थः। किं भासते इति, किं कथं भासते इति तत्र वस्तुतः आकाङ्क्षा। भासते इत्युक्तं विवर्तते इत्युक्ते किं कथं भासते इति अस्ति। तर्हि तस्य उत्तरमस्ति ब्रह्म अर्थभावेन विवर्तते इति तस्य अन्वयः। अर्थभावेन विवर्तते। किम् अर्थभावेन विवर्तते? ब्रह्म अर्थभावेन विवर्तते। अन्य सर्वं पूर्वं यदुक्तं तत्सर्वं ब्रह्मणः तत्र विशेषणानि भवन्ति। यत् अनादिनिधनम् इति अस्ति। अनादिनिधनम् अक्षरम्, अनादिनिधनम् अक्षरं यतः जगतः प्रक्रिया भवति। भवति इति सम्भवति। सम्भवति इति अत्र नास्ति। तत् पूर्ण अर्थबोधाय तस्य अध्याहारः करणीयः भवति। अर्थात् यत् अनादिनिधनं, यत् अक्षरं यतः, यस्मात्, यतः जगतः प्रक्रिया सम्भवति। यतः जगतः प्रक्रिया मृणाल्तं प्रभा जानवे तस्मिन् मित्रस्य म्यूट करोतु। यतः जगतः प्रक्रिया संभवति, संभवति इति नास्ति अत्र। तत् वस्तुतः सा क्रिया तत्र अध्याहार्या पूर्ण अर्थस्य विवरणाय संभवति। तत् शब्दतत्त्वं, तत् इत्यस्य तत्र सर्वनामः सर्वनामप्रयोगस्य अर्थः तत् शब्दतत्त्वं, शब्दस्वरूपं तत् ब्रह्म अर्थभावेन विवर्तते इति एतस्य सामान्य अन्वयः। पुनरेकवारम् अहम् अन्वयं वदामि। यत् प्रभा जाह्नवे भवती भवत्याः म्यूट करोतु कृपया।
मृणालपि एतत् कर्तुं शक्नोति। होस्ट भवती अस्ति वा? अहं तस्यां अरे म्यूट् करोमि, सा वारं वारम् अन्म्यूट् करोति। तं वदतु एकवारं फोन् कृत्वा, अन्यथा कस्यापि हस्ते दूरवाणी अस्ति चेत् सा बहु डिस्टर्ब् करोति माम्। सा वारं वारम् अन्म्यूट् करोति। अस्तु, डिलीट करोतु भवती, अन्यथा इदानीम् अण्म्यूट् अस्ति। यदि अधिकं ध्वनिः भवति भवती डिलीट करोतु ततः, अन्यथा मम डिस्टर्बेन्स् भवति, अहं वक्तुं न शक्नोमि। मम पूर्ण सैलेन्स् आवश्यकं वक्तुं। यत् अनादिनिधनम् अक्षरं यतः जगतः प्रक्रिया कंसे संभवति, संभवति इति तत्र नास्ति, संभवति इति अध्याह्रियते। जगतः प्रक्रिया संभवति, तत् तद् इत्युक्ते तद् शब्दतत्त्वं किं भवति? ब्रह्म अर्थभावेन विवर्तते इति एतस्य आशयः, अर्थ अन्वयः। वयं तत्र एकैकं पदं वयं पश्यामः। तत्र कथमस्ति? प्रथमपदमस्ति यत् इति वयं जानीमः। यत् इति यस्य विषयान् तत्र अनादिनिधनम् इति, यद् ब्रह्म, कीदृशं ब्रह्म? अनादिनिधनम् इति उक्तम्। अनादिनिधनम् इति शब्दस्य कः अर्थः? उत्पादविनाशरहितम् इति अर्थः। उत्पादविनाशरहितम्, अत एव नित्यम्। अनादिनिधनम् इत्यस्य नित्यम् इत्यर्थः। अनादिनिधनम् इति नित्यं। किमर्थं नित्यमिति? तद् अनादि अस्ति, अनन्तरं तद् अनन्तमस्ति, उत्पादविनाशरहितमस्ति। तस्य उत्पादः अपि नास्ति, विनाशः अपि नास्ति। तेन कारणेन तद् नित्यं। तेन कारणेन तद् नित्यं। तद् इतोपि वयं वदामः चेत् पूर्वापरीभावरहितम् इत्यर्थः। तस्य पूर्वोऽपि नास्ति, परोभावः अपि नास्ति, पूर्वभावः अपि नास्ति, परभावः अपि नास्ति। तेन कारणेन किं वदामः? पूर्वापरीभावरहितम् इत्यर्थः। अर्थात् पुनः द्वितीयमस्ति तत्र पूर्वापरीभावरहितम् इति एकं विवरणम्। इतोपि उपसंहृतक्रमः इति अस्ति। उपसंहृतक्रमः, यदा अस्माकं यदा अन्यत् सर्वं वयं चराचराणि वयं पश्यामः प्रपञ्चे, तत्र संहृतक्रमः अस्ति, कश्चन क्रमः अस्ति सर्वत्र। अर्थात् एवं यदा स्थानं, यदा पृथिवी भवति, अप् भवति, तेजः भवति, वायुः भवति, कालः भवति, आकाशः, यत्किमपि अस्ति तस्य सर्वस्य कश्चन संहृतक्रमः भवति, कश्चन क्रमः भवति। एतस्य तथा क्रमः नास्ति। एषः क्रमः नाम एतस्य उपसंहृतक्रमः, अर्थात् पूर्णलयावस्था अस्ति तत्र विशेष। एतद् वस्तुतः भर्तृहरि अग्रे तत्र एकम् उदाहरणं, यदा शब्दतत्त्वविषये स्फोटविषयकम् एकम् उदाहरणम् अग्रे वदति। अहं केवलं भवतां किञ्चित् एवं केवलं एक वदामि। तत्र एवमस्ति, यदा अण्डः भवति, तत्र अण्डः भवति, अण्डे कललं भवति। अण्डस्य अन्तः यः द्रवः भवति, तद् कस्यापि पक्षिणः अण्डः, तस्य अन्तः यः कललः भवति, तत्र यः द्रवरूपः भवति तस्य कललः इति नाम। यत्र कललः भवति तदेव अनन्तरं पक्षिरूपेण परिवर्तते, तदेव पक्षिरूपेण भवति। परन्तु यदा तद् द्रवावस्थायां भवति तस्य कश्चन आकारः नास्ति, कोऽपि आकारः नास्ति। परन्तु यदा तद् पक्षिणः शिशुरूपेण बहिरागच्छति, तस्य नेत्रे भवतः, नासिका भवतः, चञ्चू भवतः, सर्वं भवति, पङ्कः भवतः, सर्वं भवति। तर्हि तत्सर्वं तस्मिन् द्रवे आसीत् पूर्वं, परन्तु तस्य संहृतक्रमः नासीत्, कश्चन क्रमः नासीत्। तत्र तत्सर्वभावः तस्य अन्तः अस्ति, परन्तु तथा भिन्नभिन्नरूपेण तस्य क्रमः नासीत्। तर्हि यदा अण्डस्य अन्तः कललः भवति, तथा वस्तुतः एतद् किं वदामः? उपसंहृतक्रमः इति वदति। अर्थात् तद् वस्तुतः पूर्णं व्याप्य तिष्ठति, परन्तु तस्य कश्चन क्रमः नास्ति। तादृश नित्यम् इत्यर्थः। तर्हि अनादिनिधनम् इत्यस्य उत्पादविनाशरहितम्
पूर्वापरीभावरहितं न पूर्वभावः न परभावः स्थिरमस्ति पूर्वापरीभावरहितम् उपसंहृतक्रमं च भवति तत् तादृशम् अनादिनिधनं ब्रह्म इति अस्ति। तर्हि अनादिनिधनम् इति शब्दस्य एतद् विवरणमस्ति। तदनन्तरं पुनः अग्रे वयं गच्छामः। तत्र यत् अनादिनिधनमस्ति तर्हि तत्र उत्पत्तिविनाशरहितं सर्वत्र व्याप्तं शब्दतत्त्वम् इति उच्यते। वस्तुतः एतदेव शब्दतत्त्वं प्रपञ्चे सर्वभावरूपेण विवर्तते इति आचार्यः तत्र कथयितुमिच्छति। एतदेव शब्दतत्त्वम् एतदेव उपसंहृतक्रमं शब्दतत्त्वम् अनादिनिधनं शब्दतत्त्वं वस्तुतः किं भवति इति भिन्नभिन्नवस्तुरूपेण विवर्तते इति वक्तुम् आचार्यः इच्छति। तत्र इदानीं किञ्चित् अहं तत्र वक्तुमिच्छामि विवर्तते इति शब्दस्य विवरणं। तदनन्तरं पुनः एतस्य पुनः अनादिनिधनं ब्रह्म शब्दरूपे तत्र अनादिनिधनं ब्रह्म अर्थभावेन विवर्तते इति उक्तम्। अर्थभावेन विवर्तते इति तत्र उक्तम्। अर्थभावेन इत्युक्ते किमस्ति तस्य अर्थः? चराचरात्मकस्वरूपेण इत्यर्थः। अर्थभावः नाम चराचर वस्तु अर्थात अस्मिन् प्रपञ्चे यत्किमपि वयं यत् पश्यामः चरम् अचरं सर्वं चराचर वस्तुरूपेण किं करोति? विवर्तते इति वदति। विवर्तते इति एकया दृष्ट्या विशेषेण वर्तते इति तस्य आशयः। तत्र विवर्तते इत्यस्य भासते इति अर्थः। तत्र तदर्थम् आचार्यः सर्वदा वेदान्तशास्त्रेषु प्रसिद्धं तदेकम् उदाहरणमस्ति रज्जुसर्पबोधः इव। रज्जुसर्पभेदः यदा भवति तथा यदा वयम् अन्धकारे कुत्रापि वयं गच्छामः तत्र मार्गे कञ्चित् रज्जुं दृष्ट्वा काञ्चित् तत्र अन्धकारवशात् मनसि भ्रमः भवति एषः सर्पः इति। तर्हि वस्तुतः मनसि अज्ञानकारणेन अन्धकारकारणवशात् तत्र रज्जौ सर्पबोधः भवति। तर्हि मनसि यः पश्यति तस्य अज्ञानकारणेन रज्जुं दृष्ट्वा सः सर्पः इति चिन्तयति। तर्हि तस्य मनसि सः रज्जुः सर्परूपेण विवर्तितः, सः विवर्तः। वस्तुतः तत्र रज्जौ कोऽपि भेदः नास्ति, रज्जुरेव, तत्र भेदः नास्ति, परन्तु मनसि तथा विवर्तते, भासते, रज्जु इव सर्प इव भासते। तर्हि सर्पं दृष्ट्वा ये भावविकाराः भवन्ति ते सर्वभावविकाराः भवन्ति, उत्पद्यन्ते। तत्र एवं नास्ति रज्जुः दृष्ट्वा तस्य मनसि रज्जुः नास्ति, रज्जुः इति यः अन्यः जानाति तस्य रज्जुः अस्ति, परन्तु एकः पश्यति तस्य रज्जुः इति भ्रमः भवति, तस्य तु रज्जुरेव सर्प एव। सः सर्पं दृष्ट्वा ये कम्पनं वा भयं वा यत्किमपि वा तत्सदृश सर्वम् अनुभवति। तर्हि सः विवर्तः। तर्हि विवर्तस्य लक्षणं नाम विवर्तस्य लक्षणम् आचार्यैः उच्यते। विवर्तस्य किं वदति तत्र एतस्य अतत्वतः विवर्तो नाम अतत्वतः अन्यथा प्रथा, अतत्वतः अन्यथा प्रथा किं भवति? विवर्ततः अन्यथा प्रथा विवर्तः इत्युच्यते। अर्थात् अतत्वतः तत्त्वे भेदः नास्ति, तत्त्वं तदेव तिष्ठति, रज्जुत्वं तत्रैव तिष्ठति, रज्जुत्वे किमपि परिवर्तनं नास्ति, परन्तु अतत्वतः किं भवति? अन्यथा प्रथा भवति, अन्यथा बोधः भवति, तद् वस्तुतः विवर्तः इति। तत्तुल्यः अथवा तत्समानः इव दृश्यते तादृशः कश्चन एकः शब्दः इतोपि अस्ति, परिणामः इति कश्चन शब्दः। विवर्तः इव अपरः कश्चन शब्दः अस्ति परिणामः।
कुत्रचित् कुत्रचित् शास्त्रेषु विशेषतया वाक्यपदीयकारः विवर्तशब्दस्य अनन्तरं परिणामशब्दस्य समान अर्थे प्रयुज्यते वाक्यपदीयकारः। वस्तुतः विवर्तः परिणामः एतयोः द्वयोः मध्ये महान् भेदः अस्ति। विवर्तः नाम अहं पूर्वम् उक्तवान् अतत्त्वतः अन्यथा प्रथा भवति। परिणामः नाम तथा नास्ति, सतत्त्वतः अन्यथा प्रथा भवति। सतत्त्वतः अन्यथा प्रथा भवति इत्युक्ते तत्र तत्त्वभेदः भवति। यदा उदाहरणं वयं दुग्धे आतञ्जनं स्थापयामः। आतञ्जनं नाम किं? यदा तद् दधि निर्माणाय किञ्चित् दधि स्थापयति तद् दधि आतञ्जनम् इत्युच्यते। तर्हि दुग्धे आतञ्जनं स्थापयामः तर्हि दधिरूपेण परिणमते। दधिरूपेण परिणमते चेत् पुनः दधि दुग्धरूपेण पुनः न परिणमते। एकवारं दुग्धं दधि भवति तर्हि तद् दधिरेव भवति, पुनः तद् दुग्धरूपेण परिवर्तनं न भवति। तदेव सतत्त्वतः अन्यथा प्रथा इति। अर्थात् पूर्णरूपेण तत्त्वे भेदः भवति, तत्र परिणामः भवति। तत्त्वे भेदः नास्ति चेत् विवर्तः भवति। यदा उदाहरणाय रज्जौ सर्पबोधः जातः चेत् एकः आगत्य तत्र किञ्चित् प्रकाशः भवति, तत्र किञ्चित् टॉर्च लाइट आनयति, करदीपम् आनीय दर्शयति, तर्हि सः जानाति अरे अरे किमपि नास्ति, एतद् सः हसति, अरे एतावत्पर्यन्तम् अहं भयम् अनुभूतवान्, वस्तुतः रज्जु अस्ति। तर्हि सर्पः रज्जुरूपेण पुनः आगतः, अर्थात् तत्र भेदः नास्ति, रज्जुरेव। विवर्तः गतः, इदानीं भ्रमः नष्टः, रज्जुरेव दृश्यते तत्र। परन्तु दुग्धं दधि इत्यत्र तथा न भवति, एकवारं तत् परिवर्तितं पुनः प्रत्यागमनं नाम नास्ति, सः परिणामः। तर्हि विवर्तः परिणामः इति शब्दद्वयम्। अतत्त्वतः अन्यथा प्रथा विवर्तः, सतत्त्वतः अन्यथा प्रथा परिणामः इति अस्ति। परन्तु अत्र काचित् एवं एक किं वदामः, तत्र कश्चन विषयः अत्र अस्ति। वाक्यपदीयकारः कुत्रचित् विवर्तस्य अनन्तरं परिणामस्य एकस्मिन्नेव पर्यायरूपेण परिणामशब्दस्यापि प्रयोगं करोति इति दृश्यते कुत्रचित्, अत्र अस्ति तथा। परन्तु वाक्यपदीयस्य किमस्ति? वाक्यपदीयस्य एक व्याख्याकारः शान्तरक्षितः नाम कश्चन। शान्तरक्षितस्य तत्र एतस्यैव अनादिनिधनं ब्रह्म इति श्लोकस्य कारिकायाः विवरणं सः करोति। नाशोत्पादासमालीढं ब्रह्म शब्दमयं च यत्तस्य परिणामोऽयं भावाद्राग प्रतीयते इति अस्ति। तत्र श्लोकः एवमस्ति, नाशोत्पादासमालीढं ब्रह्म शब्दमयं च यत्तस्य परिणामोऽयं, तत्र अस्ति यत्तस्य परिणामोऽयं। अनादिनिधनं ब्रह्म इति कारिकायाः शान्तरक्षितस्य व्याख्या अस्ति एषा। कश्चन अर्थ श्लोकः तत्र परिणामः इत्युच्यते, इत्युक्ते यदा व्याकरणशास्त्रेषु वाक्यपदीयादिशास्त्रेषु कुत्रचित् तथा एवं दृश्यते, अर्थात् विवर्तस्य अनन्तरं परिणामस्य समानार्थे प्रयोगः दृश्यते। परन्तु वस्तुतः वेदान्तशास्त्रेषु तथा नास्ति। वेदान्तशास्त्रेषु द्वयोरपि लक्षणं भिन्नम् अस्ति, तदेव अहं प्रतिपादयितुम् इष्टवान्। किम्? अतत्त्वतः अन्यथा प्रथा विवर्तः, सतत्त्वतः अन्यथा प्रथा तत्र किं वदामः, तत्र परिणामः इति। तत्र एवं तत्र विवर्तते इत्यस्य विवरणं
तर्करूपेण तत्र किं भवति तत्र ब्रह्म भासते इति विवर्तते इति मया प्रतिपादितम्। इदानीं किञ्चित् इतोपि वयम् अग्रे गच्छामः तत्र विषयकं तर्हि अनादिनिधनम् अभवत् अनन्तरम् अनादिनिधनम् इति शब्दस्य विवरणं कृतं मया यत् अनादिनिधनम् अनन्तरं ब्रह्म अर्थभावेन विवर्तते इति उक्तम्। तर्हि पुनः द्वितीयमस्ति अक्षरम् इति विशेषणमस्ति। अक्षरम् इति विशेषणम् अनादिनिधनं तदनन्तरम् अक्षरम्। अक्षरस्य किमस्ति यदा यदा अक्षरं नाम यद् वयं वैखरीरूपेण विभक्तककारादिरूपेण वैखरीरूपेण उच्चारणं कुर्मः तस्य वैखर्याः वाचः निमित्तम् इति अक्षरं क्षयरहितम् इति अस्ति। अक्षरं नाम तत्र नाशरहितम् इत्यर्थः। अक्षरं नाम नाशरहितम् इत्यर्थः। तत्र तद् किमस्ति एतद् अक्षरमस्ति ब्रह्म इति अक्षरमस्ति नाशरहितमस्ति इति यदा वाचः निमित्तम् इति अस्ति तस्य विवरणम् अग्रे भविष्यति। तर्हि अक्षरस्य विभक्तककारादिवर्णरूपायाः वैखर्यायाः वाचः निमित्तमिति। वैखरी इति शब्दानामेवं चत्वारः भेदाः भवन्ति। परा पश्यन्ति मध्यमा वैखरी इति चत्वारः भेदाः भवन्ति। तत्रापि वस्तुतः परा इति नास्ति, पश्यन्ति मध्यमा वैखरी इति तथा अस्ति इति एकः पक्षः। परा पश्यन्ति मध्यमा वैखरी इति चतुर्था भवति इति अपरः पक्षः इति पक्षद्वयमस्ति। तत्र पक्षद्वयमस्ति। वाक्यपदीयकारः सामान्यतः पश्यन्ति मध्यमा वैखरी इत्येव वाक्यपदीयकारस्य मतं। तर्हि तत्र पश्यन्ति इति अवस्थां यदा कथयति, पश्यन्ति अवस्था अस्ति, सा अवस्था अस्ति योगिनः अवस्था इति। सः त्रिकालातीतज्ञानं भवति इति। पश्यन्ति इति परावाङ् मूलचक्रस्था, परावाक् मूलचक्रस्था मूलाधारे तिष्ठति इति वदति। पश्यन्ति नाभि संस्थिता, नाभिदेशे तिष्ठति। हृदिस्था मध्यमा ज्ञेया, हृदयज्ञानं हृदये भवति मनसि भवति, तद् हृदिस्था मध्यमा ज्ञेया वैखरी कण्ठदेशका इति उच्यते। वैखरी नाम यद् वयं ककार गकारादि घटपटादि रूपेण येषां शब्दानाम् उच्चारणं वयं कुर्मः तद् वस्तुतः वैखरी इति अस्ति। तर्हि वैखरी इति एतस्य विभक्तककारादि रूपाणाम् अक्षराणां वस्तुतः निमित्तं नाम पश्यन्ति अस्ति। पश्यन्ति इति अवस्था अस्ति। तत् केवलं योगिनः एव अवगन्तुं शक्नुवन्ति। ततोपि पुनः अग्रे ततोपि पृष्ठे वस्तुतः परा पश्यन्ति मध्यमा वैखरी इति चतुर्था। परा तदा पश्यन्ति एकमेव अस्ति इति केषाञ्चन मतं। परा इति विशेषः अस्ति। तद् यदा वयं वदामः, यदा पश्यन्ति इति योगिनामेव तद् भवति। पश्यन्ति क्रमरहिता अस्ति, तदेव अहं पूर्वम् उक्तवान्, क्रमरहिता अस्ति पश्यन्ति। परा इति अस्ति तद् वस्तुतः पारमार्थिक अवस्था अस्ति इति। यदा वयं वेदान्तेषु ब्रह्म साक्षात्कारः इति उच्यते, ब्रह्म साक्षात्कारः इति उच्यते, अर्थात् ब्रह्म तत्त्वज्ञान प्राप्तिः इति भवति। ब्रह्म तत्त्वज्ञान प्राप्तिः भवति, सा अवस्था अस्ति वस्तुतः परा इति उच्यते। कारण तस्याम् अवस्थायां पुनः किमपि नास्ति। तद् शब्द ब्रह्म प्राप्ति इति भवति। तद् मोक्षः इति वेदान्तिनः वदन्ति। तद् भिन्न भिन्न आचार्याणां भिन्न भिन्न मते तत्र व्यवहारः भवति। तत्र तथा एवं नास्ति। तदनन्तरं पुनः किमपि नास्ति। परा इति वस्तुतः मोक्ष अर्थात् शब्द ब्रह्म तत्त्वज्ञानं, शब्द ब्रह्मस्य साक्षात्कारः, शब्द ब्रह्मणः साक्षात्कारः इति परा इति तदस्ति एकः। परन्तु पश्यति इति योगिनाम् अवस्था अस्ति। पश्यन्ति इति
तं पश्यन्ति इति शब्दमेव आचार्यः अत्र तद् किं यदक्षरं शब्दतत्त्वम् इत्यनेन वक्तुम् इच्छति। अर्थात् अत्र शब्दतत्त्वम् इत्यस्य कः अर्थः भवति? शब्दतत्त्वम् इत्यस्य शब्दस्वरूप, तत् शब्दस्वरूपं ब्रह्म। कीदृशशब्दस्वरूपं ब्रह्म? पश्यन्ति शब्दस्वरूपं ब्रह्म। पश्यन्ति इति अवस्थायां, पश्यन्ति इति अवस्थायां यत् शब्दं ब्रह्म अस्ति तदित्यर्थः। तर्हि किं किं जातं? यत् अनादिनिधनं यतः जगतः प्रक्रिया संभवति इति इदानीम् अपरः विषयः। यतः जगतः प्रक्रिया संभवति, जगतः प्रक्रिया, जगतः व्यवहारः। जगतः व्यवहारः नाम यदा वयम् इदानीं व्यवहारं कुर्मः खलु, यदा यदा तत्र किं वदामः, घटपटादि व्यवहारः भवति जगति, यत्किमपि चराचररूपेण यत्किमपि दृश्यते तत्सर्वं जगतः किं भवति? तत्र जगतः किं वदामः, व्यवहारः इति, प्रापञ्चिकः व्यवहारः इत्यर्थः। जगतः, जगत् नाम प्रपञ्चः, जगतः इति प्रपञ्चस्य प्रक्रिया। प्रक्रिया नाम अत्र घटपटादिरूपेण यत्किमपि व्यवहारः दृश्यते, जगद्रूपेण यद् दृश्यते तद् वस्तुतः ब्रह्म। अर्थात् यतः जगतः प्रक्रिया संभवति तत्, यतः जगतः प्रक्रिया संभवति तत् शब्दतत्त्वं, पश्यन्ति रूपं शब्दतत्त्वं, शब्द ब्रह्म किं भवति? शब्दतत्त्वं ब्रह्म अर्थभावेन विवर्तते इत्यर्थः। अतः तद् ब्रह्म अर्थभावेन विवर्तते। अर्थभावेन विवर्तते अर्थात् अर्थभावेन विवर्तते इत्युक्ते चराचरात्मक रूपेण तथा भासते। विवर्तते इत्युक्ते भासते। वेदान्तिनः किं वदन्ति? वेदान्तिनां ब्रह्म इति परब्रह्म इति वदति। तत्र तेषां परमात्मा इति संकल्पः। परमात्मा तद् वस्तुतः विवर्तरूपेण भासते, विवर्तः भवति। परमात्मनः विवर्तः भवति प्रपञ्चमिति, पूर्णचराचरमिति वेदान्तिनः वदन्ति। एतद् साङ्ख्यानामपि भवति, साङ्ख्यानामपि भवति अथवा योगे सर्वेषामपि भवति। सर्वेषां योगिनः कैवल्यम् इत्युच्यन्ते, साङ्ख्यानां परमपुरुषार्थम् इति तत्र वदन्ति। सर्वेषामपि अन्ततो गत्वा मोक्षः इति, परमानन्दः इति मोक्षः इति तद्वस्तुतः तत्रैव वस्तुतः वैयाकरणानामपि शब्दब्रह्म इति तत्त्वं तत्र भवति। तत्र वस्तुतः पूर्वमेव अहम् उक्तवान् यद् वैखरीरूपेण यदुच्यते सः शब्दः तु नास्ति। तद् यदा शब्दः इति श्रूयते वयम् एवं न चिन्तनीयम् अस्माभिः, यद् वयम् उच्चारणं कुर्मः एतस्य शब्दस्य, यदा नदीनां कलकलारवः वा, पक्षिणां कूचनं वा, अथवा मानवानां यद् वैखरीरूपेण यदुच्यते तद् वा, अत्र शब्दः इति विवक्षा नास्ति। अत्र शब्द इति विवक्षा नाम पश्यन्ति रूप योगिनामेव अन्तरात्मनि वर्तमानं यत् शब्द ब्रह्म तत्त्वं तत् शब्दमिति अत्र एतस्य आशयः। तत्र एतदेव वस्तुतः एतस्मादेव पुनः अन्यत् सर्वं तत्र भवति इति वयम् अग्रे पुनः पठामः। तत्र पश्यतु, तत्र यदा एवमस्ति वेदान्तेषु अपि उच्यते वागेव विश्वा भुवनानि जज्ञे। मुण्डकोपनिषदि इति मन्ये वागेव विश्वा भुवनानि जज्ञे इति अस्ति। अर्थात् वागेव वस्तुतः एतस्य सर्वस्य कारणमिति। अत्र वैशेषिकाः एतस्य पदार्थम् इत्युच्यन्ते, पदार्थम् इति उच्यन्ते। वेदान्तिनः ब्रह्म इत्युच्यन्ते। एतत् सर्वं सङ्केतः भो, सङ्केतः। अर्थात् एतत् सङ्केतः, अर्थात् एतत् दर्शयितुं किमपि सङ्केतः आवश्यकः। सङ्केतः नाम कः अर्थः? सङ्केतः नाम अस्मात् शब्दो अयम् अर्थो बोद्धव्यः इति ईश्वरेच्छा। सङ्केतः नाम अस्मात् शब्दात् अयम् अर्थो बोद्धव्यः इति ईश्वरेच्छा इति नैयायिकाः। तदेव स एव सङ्केतः इति वैयाकरणाः। अस्मात् शब्दात् अयम् अर्थः बोद्धव्यः इति ईश्वरेच्छा शब्दः।
सैव संकेतः इति परमलघुमञ्जुषायां नागेशभट्टः एषः संकेतः एषः संकेतितः शब्दः कारणं कथंचित् अवगमयितुं कश्चन प्रयासः तदर्थम् एतत् सर्वं वस्तुतः संकेतः इत्युच्यते तत्र वैशेषिकाः पदार्थ इति संकेतेन उच्यते वेदान्तिनः ब्रह्म इति संकेतेन उच्यन्ते तदेव वस्तुतः शाब्दिकाः शब्दतत्त्वम् इति संकेतेन उच्यते यदा ब्रह्म वा भवतु पदार्थो वा भवतु शब्दतत्त्वं वा भवतु समानम् एते त्रयः अपि शब्दाः संकेतिताः शब्दाः अर्थात् परमतत्त्वं प्रति संकेतितः शब्दः इत्यर्थः तर्हि तदेतद् यदा वयं तदेव अग्रे अपि भर्तृहरिणा भिन्नभिन्नस्थानेषु यदा पश्यतु अर्थप्रवृत्तितत्त्वानां शब्दा एव निबन्धनम् अर्थप्रवृत्तितत्त्वानां शब्दा एव निबन्धनम् इति अग्रे वाक्यपदीयस्य ब्रह्मकाण्डे एका कारिका अस्ति अर्थप्रवृत्तितत्त्वानाम् अर्थप्रवृत्ति नाम इदानीं विश्वे यत् जगतः प्रक्रिया भवति चराचर प्रपञ्चस्य अर्थप्रक्रिया तस्य शब्दा एव निबन्धनम् इति एकत्र भर्तृहरिणा वदति अनन्तरम् अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते इति अन्यत्र ब्रह्मकाण्डे एताः सर्वाः कारिकाः वयं पठामः अग्रे केवलम् एतद् इदानीम् उक्तवान् इत्येव तदनन्तरं तत्र वस्तुतः एतस्यैव विषये एकं मुण्डकोपनिषदि एकः मन्त्रः अस्ति तत्र तदपि अहं किञ्चित् भवतां ज्ञानाय अत्र वदामि यथा सुदीप्तात् पावकात् विस्फुलिङ्गाः यथा सुदीप्ताद् पावकाद् विस्फुलिङ्गाः सहस्रशः प्रभवन्ते स्वरूपाः तथा अक्षराद् विविधाः सौम्यभावाः प्रजायन्ते तत्र चैव अपीयन्ति इति अस्ति एकः मन्त्रः एषः मुण्डकोपनिषदः मन्त्रः अस्ति किमस्ति यथा सुदीप्तात् पावकाद् विस्फुलिङ्गाः सहस्रशः प्रभवन्ते स्वरूपाः तथा अक्षराद् विविधाः सौम्यभावाः प्रजायन्ते तत्र चैवापि यान्ति तत्र एवं वदति तत्र यदा सुदीप्तात् पावकात् स्फुलिङ्गाः यदा निस्तरन्ति पावकः भवति यदा एवं महान् अग्निः ततः एवं समानरूपाणि अग्निस्फुलिङ्गाः यथेष्टम् उद्भवन्ति ततः पुनः एते उद्भूताः स्फुलिङ्गाः तत्रैव अपीयन्ति तत्रैव तस्य लयः अपि भवति ततः एव बहिरायाति पुनः तत्रैव समायान्ति इति तत्र मुण्डकोपनिषदि एकः मन्त्रः एक एव ब्रह्म तस्मादेकस्मादेव ब्रह्मणः अथवा शब्दब्रह्मणता एवं भिन्नभिन्नरूपेण यदा वयम् एतस्य प्रपञ्चस्य चराचरात्मकप्रपञ्चस्य प्रक्रिया जाता इति आचार्यः अत्र कथयितुम् इच्छति तदेव पुनरेकवारं पश्यतु अनादिनिधनं यत् अनादिनिधनम् अक्षरं यतः जगतः प्रक्रिया संभवति तत् शब्दतत्त्वं ब्रह्म अर्थभावेन इत्युक्ते खडादिरूपेण विवर्तते भासते इति तस्य अर्थः अर्थात् तत्र जगत् तस्य कारणं किमस्ति इति प्रश्नः एतद् शब्दब्रह्म अस्ति तर्हि शब्दब्रह्म अस्ति चेत् कथम् एवं चराचररूपेण प्रपञ्चरूपेण एवं घटपटादिरूपेण किमर्थं भासते एवम् इति अर्थभावेन भासस्य कारणं किमस्ति कारणं तदेव अस्ति किम् अविद्या कारणं नाम अविद्या कारणेन यथा वयं दृष्टवन्तः रज्जौ सर्पदर्शनं केन कारणेन भवति
रज्जौ सर्पदर्शनं कथं भवति? अन्धकारवशात्। अन्धकारवशात्। तत्र वस्तुतः रज्जौ सर्पः अस्ति वा? नास्ति। किञ्चित् समानरूपता अस्ति। यदा वयं पूर्वम् उक्तवन्तः अग्नि अनन्तरं स्फुलिङ्गाः इव, कदाचित् किञ्चित् समान आकृतिः अस्ति, परन्तु रज्जौ सर्पः नास्ति। रज्जौ सर्पस्य भ्रमः रज्जोः दोषः नास्ति। सः दोषः यः द्रष्टा भवति तस्य दोषः। तस्य कारणं नाम तत्रत्य अन्धकारः। तत्र यः अन्धकारः अस्ति, यः सः अन्धकारः यदा नष्टः भवति तस्मिन्नेव क्षणे सपदि कदा पश्यतु कदा कदा एतस्य भेदः भवति इति फ्राक्षन् आफ् सेकेण्ड्स् तद् वयं वक्तुं न शक्नुमः। यदा यदा उदाहरणं भवतः प्रकोष्ठे अन्धकारः, भवन्तः तत्र लैट् स्थापयन्ति इति चिन्तयतु। कदा प्रकाशः उद्भूतः, कदा अन्धकारः नष्टः इति वक्तुं शक्नोति वा? न वक्तुं शक्यते। यदा भवन्तः आन् कृतं कस्मिन् समये लैट् आगतम् अन्धकारः नष्टः, तर्हि कस्मिन् समये अन्धकारः आगतः, कस्मिन् समये एतत् नष्टः इति वक्तुं वयं न शक्नुमः। एवमेव अस्ति, यदा प्रकाशे जाते रज्जोः सर्पबोधः नष्टः। एवमेव ब्रह्मणः विवर्तितस्य चराचर प्रपञ्चस्य अर्थरूपस्य यदा शब्द ब्रह्म ज्ञानं भवति तस्मिन्नेव क्षणे ज्ञानेन अज्ञानस्य नाशः भवति। तत् कदा ज्ञानस्य नाशः, ज्ञानस्य उत्पत्तिः, कदा अज्ञानस्य नाशः इति समयभेदः नास्ति, तथा वक्तुं न शक्यते। तद् यस्मिन् क्षणे यदा लैट् स्थापयति, यदा लैट् भवति अन्धकारः नश्यति, प्रकाशः जायते अन्धकारः नश्यते इति भवति। तद्वद् अस्ति एषा अवस्था। तर्हि विवर्तस्य कारणं नाम अज्ञानं। विवर्तस्य कारणं नाम अज्ञानमेव। तर्हि अज्ञानस्य भिन्न कारणानि भवन्ति। अज्ञानम् इति सामान्य विषयः। अविद्या इति उच्यते। अविद्या कारणेन इति वयं तत्र आचार्यः वदति बाह्यार्थवासनया, वासना इति उच्यते। वेदान्तेषु कश्चन अपरः शब्दः अस्ति वासना इति। वासना इति भवति। तद् बाह्यार्थवासनया अविद्यरूपया अर्थभावेन घटपटादिरूपेण विवर्तते। इदं शब्दब्रह्म इति एतस्य सामान्यतः एतस्य विवरणमस्ति। पुनरेकवारम् अन्वयं पश्यामः। यत् अनादिनिधनम् अक्षरं यतः जगतः प्रक्रिया, अहं पुनरपि एकवारं वदामि, यतः जगतः प्रक्रिया संभवति इति तत्र नास्ति, तद् भवताम् अन्वये योजनीयं, तदा एव तस्य सम्यक् रूपेण अवबोधः भवति। यतः यस्माद् जगतः प्रपञ्चस्य प्रक्रिया व्यवहारः संभवति, तत् यस्माद् इत्यस्य तत् इति कनेक्षन्, तत् शब्दतत्त्वं शब्दस्वरूपं ब्रह्म अर्थभावेन चराचरात्मकरूपेण विवर्तते इति एतस्य कारिकायाः आशयः, अन्वयः, आशयः च इति एतावद् वस्तुतः एतस्य कारिकायाः आशयः। एतावदेव यत्र वक्तव्यमस्ति। एतस्याः कारिकायाः विषये अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति पूर्णकारिका। एतावदुक्त्वा वयम् अग्रे गच्छामः। इदानीम् एतं श्लोकम्, एतां कारिकां वयम् एकवारं पठामः। एकवारं पठित्वा अग्रिमां कारिकां पठामः। अहं पश्यामि अग्रिमा कारिकायाः विवरणं पूर्णमध्ये भवति वा न जानामि, परन्तु वयम् आरम्भं कुर्मः। इदानीं 15 निमेषाः इतोपि समयः अस्ति। अस्तु, अहं पठामि। केचन द्वित्रिजनाः भवन्तः मैक् आन् कृत्वा अनुवदन्तु। येषां गृहे कोलाहलः अस्ति ते मा उद्घाटयन्तु। अनादिनिधनं ब्रह्म अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं शब्दतत्त्वं निरक्षरं विवर्तते अर्थभावेन
विवर्तते अर्थभावेन प्रक्रिया जगतो यतः प्रक्रिया जगतो यतः अग्रिमा कारिका अस्ति एकमेव यदाम्नातम् एकमेव यदाम्नातं नातं भिन्नं शक्तिव्यपाश्रयात् भिन्नं भिन्नं शक्तिव्यपाश्रयात् अपृथक्त्वेऽपि शक्तिभ्यः अपृथक्त्वेऽपि शक्तिभ्यः शक्तिभ्यः पृथक्त्वेनेव वर्तते। पृथक्त्वेनैव वर्तते। एव वर्तते पुनरेकवारं पठामः। एकमेव यदाम्नातम् एकमेव नाम्नातं नातं भिन्नं शक्तिव्यपाश्रयात् भिन्नं भिन्नं शक्तिव्यपाश्रयात् शक्तिव्यपाश्रयात् अपृथक्त्वेऽपि शक्तिभ्यः अपृथक्त्वेऽपि अपृथक्त्वेऽपि शक्तिभ्यः शक्तिभ्यः पृथक्त्वेनेव वर्तते। पृथक्त्वेनैव वर्तते। त्वेनैव वर्तते एवम् इदानीं सर्वासामपि कारिकाणाम् एका भूमिका भवति, अवतारिका भवति। इदानीम् अहं पूर्वमेव उक्तवान् प्रथमकारिकातः आरभ्य चतुर्थकारिकापर्यन्तं ब्रह्मस्वरूपप्रतिपादनम् अस्ति इति उक्तम्। तत्र एवमस्ति प्रश्नः, भवता किमुक्तं शब्दब्रह्मो नाम एकमस्ति इति उक्तम्। एकस्यैव शब्दब्रह्मणः भिन्नभिन्नरूपेण विवर्तः अस्ति इति उक्तम्। तर्हि एकस्यैव शब्दब्रह्मणः कथं विचित्र घटपटादिकार्यजनकत्वम् एकस्मात् विचित्रकार्योत्पत्तेः अदर्शनात् इति प्रश्नः। अर्थात् एकवस्तु अस्ति, एकमस्ति किमपि, तस्मात् किं कथं विचित्रकार्योत्पत्तिः भवति इति प्रश्नः। शब्दतत्त्वं नाम एकमस्ति, एकस्य शब्दब्रह्मणः कथं विचित्रघटपटादिकार्यजनकत्वम् इति तत्र भूमिका अस्ति, तस्य अवतारिका अस्ति। एकैकस्यापि श्लोकस्य काचित् अवतारिका भवति। यदा उदाहरणाय पश्यतु, यदा मृत्तिका अस्ति, मृत्तिकातः घटः भवति, परन्तु मृत्तिकातः पटः तु न भवति, मृत्तिका तु घटः एव भवति। तन्तु भवति, तन्तुसमवायेन पटः भवति, तन्तुसमवायः पटः इति उच्यते। तत्तु तन्तुसंयोगः पटः। पटस्य कारणं नाम तन्तुसंयोगः। परन्तु तन्तुसंयोगेन घटः तु न जायते, तन्तुसंयोगेन पटः जायते। अर्थात् मृत्तिकातः घटः जायते, तन्तुसंयोगेन पटः जायते। अर्थात् किमपि वा भवतु, तस्य कारणं भवति, तस्य एक कारणात् कार्योत्पत्तिः भवति। परन्तु अत्र तथा नास्ति। अत्र तु शब्द इति भवतां हस्ते एकमेव अस्ति। तत्र तु मृत्तिका भिन्ना अस्ति, कारणम् एकैकस्य कारणं भिन्नम् अस्ति। तत्र भिन्नभिन्नकारणानि भवन्तः वदन्ति, भवन्तः संयोगकारणम् इति वदतु, समवायिकारणम् इति वदतु, संयोगसमवायिकारणम् इति वदतु, तत्सर्वं भिन्नभिन्नकारणानि भवन्ति। परन्तु ततः तद् यदस्ति कारणे तदेव कार्येपि प्रतिफलति, यत् कारणे अस्ति तदेव कार्ये भवति। परन्तु अत्र तथा नास्ति। भवताम् एकं नाम शब्दब्रह्म इति उक्तं, तर्हि तस्मात् शब्दब्रह्मणः तत्र कथं घटः अपि भवति, तथा पटः अपि ततः एव भवति इति व्यावहारिकं भवति तद्। तर्हि तत्र शब्दतत्त्वस्य सर्वकार्यजनकत्वं कथम् इति विषयः। तदेव वस्तुतः अवतारिका। एतस्याः कारिकायाः अवतारिका नाम शब्दब्रह्मणः सर्वकार्यजनकत्वं कथम् इति।
अर्थात कथम एवं सर्वकार्याणामपि उत्पत्तिः अथवा उत्पत्तिः इति योग्यं नास्ति। अहं केवलं यदा व्याकरणशास्त्रे लोपः इत्यादिकं वयं वदामः एषः सङ्केतः अर्थात् उत्पत्तिः इति। वस्तुतः उत्पत्ति नास्ति, उत्पत्ति इति भिन्नं। बीजात् अङ्कुरः जायते इति उत्पत्ति भवति, अत्र भासते, अत्र विवर्तः अस्ति। परन्तु कदाचित् अस्माकमपि भ्रमकारणेन वयमपि विवर्ते एव भवामः खलु। तेन कारणेन अस्माकं वाक्ये अस्माकं व्यवहारे अपि सा तद् अज्ञानं तु भवत्येव। तेन कारणेन अहम् उत्पत्ति इति उक्तवान्। उत्पत्ति तु न भवति अत्र तु किं भवति, विवर्तः भवति, भासते, भिन्नभिन्नरूपेण भासते। तर्हि एकस्मात् अनेककार्यजनकत्वं कथं भवति इति तद् वस्तुतः व्याकरणशास्त्रेपि वदति। व्याकरणशास्त्रेपि लोप इत्यादिकं यद् भवति तत् सर्वं वस्तुतः काल्पनिकं, तथा किमपि नास्ति। शब्दस्य लोपः वा, शब्दस्य आगमः वा, शब्दस्य आदेशः वा भवति, तत्सर्वं व्यावहारिकदृष्ट्या काल्पनिकमस्ति, तत् किमपि वस्तुतः सत्यं नास्ति। तेन कारणेन अहं वदामि MA वर्गेषु एव वाक्यपदीयं पाठनीयमस्ति, प्राक्शास्त्रीकक्षायां न पाठनीयं। तर्हि छात्राः पृच्छेयुः, तर्हि किमर्थम् एतत् सर्वं सिद्धान्तकौमुदी वयं पठामः, एतत् सर्वं काल्पनिकम् अस्ति चेत्। तेन कारणेन एतत् तस्मात् कारणादेव वाक्यपदीयं MA कक्षायां स्थापयति। अन्यथा पुनः वदे भर्तृवर्येण उक्तमस्ति सर्वं काल्पनिकमस्ति, तर्हि एतत् किमपि पठनीयं नास्ति इति। तथा नास्ति, तत् व्यावहारिकदृष्ट्या भवति, व्यावहारिकदृष्ट्या भवति। तद् अहं प्रथमदिवसेपि उक्तवान्, वर्णाः, पदानि, वाक्यानि, एतत् सर्वं वस्तुतः व्यावहारिकं तत्र अस्ति। तद् वस्तुतः किमपि सत्यं नास्ति। स्फोटो नाम सत्यं, नित्यशब्दब्रह्म एव सत्यम् इति वयम् अग्रे पश्यामः। अस्तु, तर्हि प्रश्नः अवगतः। एकस्यैव शब्दब्रह्मणः विचित्रघटपटादिकार्यजनकत्वम् एकस्मात् विचित्रकार्योत्पत्तेः अदर्शनात् इति। एकस्मात् विचित्रकार्योत्पत्तेः अदर्शनात् तथा न दृश्यते लोके, तस्मात् प्रश्नः कथम् एतद् भवति इति। तस्य उत्तरमस्ति एतत्, एकमेव यदाम्नातं भिन्नं शक्तिव्यपाश्रयात् अपृथक्त्वेऽपि शक्तिभ्यः पृथक्त्वेनैव वर्तते इति अस्ति। तत्र एकैकं पदं पश्यामः। एकम् एव यद् आम्नातं भिन्नं शक्तिव्यपाश्रयात् अपृथक्त्वेऽपि, अपृथक्त्वे अपि न पृथक्त्वे अपि इति, अपृथक्त्वेऽपि शक्तिभ्यः पृथक्त्वेन इव, महत्वपूर्णमस्ति, पृथक्त्वेन इव, सत्यं नास्ति, पृथक्त्वेन इव वर्तते इति उक्तम्। इति सामान्यतः कारिकायाः पदच्छेदः। एकम् एव यत् आम्नातं भिन्नं शक्तिव्यपाश्रयात् इति। शक्तिव्यपाश्रयात् इति शक्तीनां नाम घटपटादि विचित्र कार्यजननयोग्यतां व्यपाश्रयात् इति। व्यपाश्रयो नाम आश्रयः, विशेषेण आश्रयः, व्यपाश्रयात् इति। व्यपाश्रयात् इत्युक्ते आश्रयणात् इत्यर्थः। तत्र व्यपाश्रयात् अपृथक्त्वे अपि शक्तिभ्यः पृथक्त्वेन इव वर्तते इति श्लोकस्य पदानि। एकैकं पदं पश्यामः। अन्वयक्रमः एव अस्ति कारिकायां क्रमः तु अन्वयक्रमः एव अस्ति। तत्र यत् किञ्चित् शब्दब्रह्म एकमेव अद्वितीयं ब्रह्म इति यदित्युक्ते एकमेव इति उक्तम्। एकमेव इति मुनिभिः आम्नातं, मुनिः आम्नातम्, आम्नातं नाम कथितम् इत्यर्थः। आम्नातं नाम कथितम् इति। यत् इत्युक्ते पूर्वोक्त शब्दब्रह्म, यत् शब्दब्रह्म एकमेव इति पूर्वमेव मुनिभिः आम्नातं, मुनिभिः कथितं। तद् स्मरतु।
एकमेव अद्वितीयं ब्रह्मा इति मुनिभिः उक्तं। वस्तुतः ब्रह्म एकमेव अस्ति, एकमेव अद्वितीयं ब्रह्मा। अद्वैत एक एव अभवत्, अद्वैत एक एवोऽभवत्, सलिल एवैको द्रष्टा इति मन्त्रम्, इति श्रुतिवाक्यमस्ति। एकमेव द्वितीयं ब्रह्मा, अद्वैत एक एवाभवत्, सलिल एवैको द्रष्टा इति श्रुतिभिः एकमेव इति आम्नातम्, अर्थात् भिन्नं भिन्नं नास्ति इति तत्र एवं वदति। तत्र यदा वयं वदामः जलं, जलात् जलात् किं वदामि, जलात् किं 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 वदति, बुद्बुदः जायते, जलात् बुद्बुदः जायते, जलात् तरङ्गाः जायन्ते, जलात् तरङ्गाः, समुद्रं वयं पश्यामः, समुद्र तत्र वयं पश्यामः, जलात् तरङ्गः जायते, जलात् जलात् बुद्बुदः जायते, तत्र सर्वं वस्तुतः जलमिति जलमेव तत्त्वं। छान्दोग्योपनिषदः 6 अध्याये तत्र यत् ज्ञातं, यत् एकमेव ज्ञातं, तत्र सौम्य इति तत्र एक संवादः अस्ति। तत्र यद्भवति, यदि एकमेव विज्ञातं सर्वं विज्ञातं भवति इति, तत्र सुवर्णं यत् पिण्डं तत् जिज्ञानाति तर्हि सर्वं जानाति इव, तथा अत्रापि एवमस्ति। तद् एकमेव यत् आम्नातं प्रतिपादितं शब्दब्रह्म शक्तिव्यपाश्रयात्, शक्तिव्यपाश्रयात् इत्युक्ते विविध बोध प्रक्रियया सह संबन्धितत्वात् इति, अर्थात् बोध प्रक्रियया संबन्धितत्वात्। तदेव तत्र किमुक्तं, शक्तीनां घटपटादि विचित्र कार्य जनन योग्यतारूपाणाम् आश्रयणात् किं भवति, तत्र तत् शब्द ब्रह्म शक्तिव्यपाश्रयात् विविधबोध प्रक्रियया सह संबन्धितत्वात् भिन्नं भिन्नं, तत्र कश्चन शब्दः, तत्र क्रियापदम् अस्माभिः अध्याहरणीयं भवति। भिन्नं प्रतिभाति, तत्र वयं तद् फुल् स्टाप् कुर्मः, तथा किञ्चित् सरलतया अवगन्तुं शक्यते। यत् एकमेव मुनिभिः आम्नातम् इति, मुनिभिः इति अत्र नास्ति, परन्तु वयं तद् अध्याकारं कुर्मः। मुनिभिः आम्नातम्, तत्र कंसे स्वागमनीयं भवति तद्। यत् एकमेव मुनिभिः आम्नातम्, आम्नातम् इति अस्ति तत्र। केन कैः आम्नातं, कैः उक्तं, कैः प्रतिपादितं, मुनिभिः, ऋषिभिः, मन्त्रद्रष्टारः ये ऋषयः सन्ति तैः, आध्यात्मिकैः आचार्यैः इत्यर्थः। तर्हि यत् एकमेव मुनिभिः आम्नातं, मुनिभिः आम्नातं, तत् नास्ति तत्र, तदपि अध्याहरणीयं। तत् यत् एकमेव इति मुनिभिः आम्नातं, तत् नानाशक्तिव्यपाश्रयात्, शक्तिव्यपाश्रयात् इति अस्ति तत्र, अहं नाना इति इतोपि योजयामि। नानाशक्तिव्यपाश्रयात् विविध शक्तीनाम् आश्रयणात् किं भवति, आश्रयणात् भिन्नं भिन्नं प्रतिभाति, भिन्नम् इव प्रतिभाति, अर्थात् भिन्नरूपेण प्रतिभाति। अपृथक्त्वे अपि, वस्तुतः भिन्नं नास्ति, अपृथक्त्वे अपि, अपृथक्त्वे अपि इत्युक्ते एकस्य विभिन्नरूपता अनुपपन्न इत्यत आह, अपृथक्त्वेपि अभिन्नत्वेपि इत्यर्थः। अपृथक्त्वे अपि इत्यस्य अभिन्नत्वे अपि, अभिन्नत्वे अपि ब्रह्मा किं भवति, पृथक्त्वेन शक्तिभ्यः, भिन्नशक्तिभ्यः, भिन्न शक्तिभ्यः नानाशक्तिकारणेन, भिन्नशक्तिभ्यः नाम नानाशक्तिकारणैः पृथक्त्वेन इव,
भिन्नम् इव विविधम् इव अनेकरूपम् इव वर्तते तिष्ठति इत्यर्थः। इति सामान्यतः एतस्याः कारिकायाः आशयः। एतस्य किञ्चित् विवरणम् अहं करिष्यामि। वयम् इदानीम् अस्माकम् अद्य वयम् अत्र तिष्ठामः। श्वः एतस्य किञ्चित् विवरणेन सामान्यम् अर्थम् अहम् इदानीम् उक्तवान्। एतस्य किञ्चित् विवरणेन सह वयं श्वस्तनवर्गम् आरम्भं कुर्मः। श्वः शुक्रवासरः अस्माकं वर्गः भवति, तद् रेकार्डिङ्ग्